ॐ श्री गणेशाय नमः। श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। स्वस्तय नमः। हरिः ॐ आनो भद्राक्रतवो यन्तु विश्ववतो दब्धासो अपरितास उद्भिदः देवानो यथा सदमिदवृधे असन्न प्रायुगो रचितारो दिवे दिवे देवानां भद्रसुमतिर्यूयतां देवानां गुंरातिरभि नो निवर्तताम् देवानां गं संख्यामुपसेदिमा वयं देवा न आयुः प्रतिरन्तु जीवसे तन्पूर्वया निविदाहुमहे वयं भङ्गं मित्रमदितिं दक्षमस्त्रिधम् अर्यमणं वरुणः गुं सोममाश्विना सरस्वती न शुभगामयस्करत् तन्नो वातो मयो भूवातु भेषजं तन्माता पृथिवी तद्भिताधौ तद्ग्रवाणः सोमसुतो मयो भुवस्तदश्विनार्णुतं धिष्णयायुवम् तमेशानं जगतस्थस्तुथस्पतिं धियञ्जिन्वमवसेहुमहे वयम् पूखानो यथा वेदसामसदवृधेराचिता वायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदा स्वस्ति नस्ताक्षयो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वामरुतः पृश्निमातर शुभं वायावानो विदथेषु जगमयः अग्निजिह्वा मनवसुरचक्षसो विश्वे नो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्रः स्थिरैरङ्गैस्तुष्टुवागुंस्तनूभिर्व्यसेमहि देवहितं यदायुः शतमिन्नु शरदो अन्ति देवा यत्र नश्चक्राजरसं तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानो मध्यारिरिषतर्युगन्तो आदितिर्धौरदितिरन्तरिक्षमदिर्तिमाता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वमम् ॐ धौ शान्ति अन्तरिक्षय गुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधय शान्तिः
वनस्पतयः शान्तिर्विश्वदेवाः शान्तिर्ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समिहसे ततो न अभयं कुरु सं नः कुरु प्रजाभ्यो भयं न पशुभ्यः सुशान्तिर्भवतु सुशान्तिर्भवतु सुशान्तिर्भवतु। ॐ श्रीमन्महागणाधिपतये नमः। ॐ लक्ष्मीनारायणाभ्यं नमः। ॐ उमामहेश्वराभ्यं नमः। ॐ पाणिहिरण्यगर्भाभ्यं नमः। ॐ शचीपुरन्दाराभ्यं नमः। ॐ मातापितृचरणकमलभ्यो नमः। ॐ इष्टदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ ग्रामदेवताभ्यो नमः। ॐ वास्तुदेवताभ्यो नमः। ॐ स्थानदेवताभ्यो नमः। ॐ सर्वेभ्यो देवभ्यो नमः। ॐ सर्वभ्यो ब्रह्मणेभ्यो नमः। ॐ सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। ॐ शान्तिः ॐ शान्तिः ॐ शान्तिः।